तर्हि ईदुदेत् द्विवचनं प्रगृह्यं न लिखामि यतोहि प्रगृह्यसंज्ञा तु करिष्यते एव। अस्तु, ईदुदेत् द्विवचनं प्रगृह्यम् इत्येव अस्ति सूत्रं खलु। तर्हि एतत् अत्र ईदुदेत् इति एकं पदम्, अत्रापि पदद्वयम् अस्ति। ईदुदेत् इति एकं पदं, पुनः द्विवचनम्। आं वदन्तु। एतत् द्विवचनम्, एतत् जातं खलु। दकारं हलन्तं लिखामि चेत् द्विवचनम्। अस्तु, ईदुदेत् द्विवचनं प्रगृह्यम् अस्ति अनन्तरम्, अतः प्रगृह्यम् इति प्रगृह्यसंज्ञा बोधकं पदम् अस्ति। ईदुदेत् द्विवचनम्। अस्तु, शृण्वन्तु, वचनं पुनः प्रगृह्यम् अस्ति। अस्तु, प्रगृह्यम् इति संज्ञाबोधकं पदं, पुनः अयं च खण्डः ईदुदेत् द्विवचनम् इति एष संज्ञिखण्डः अस्ति। अस्तु, अत्रापि पदद्वयम् अस्ति। ईदुदेत् इति एकं पदं, पुनः द्विवचनम् इति द्वितीयं पदं। किमस्ति? ईदुदेत् पुनः द्विवचनम्। अस्तु, ईदुदेत् इति एकं पदम् अस्ति, पुनः द्विवचनम् इति अपरं पदम्। ईदुदेत् इति पदं समस्तं भवति। कीदृशम् अस्ति? समस्तं पदं भवति। या अस्माभिः अस्य समासः अपि दृष्टः आसीत् किञ्चित्। ईत् च ऊत् च एत् च इति ईदुदेत्। अस्तु, अत्रापि द्वन्द्वसमासः अस्ति, किन्तु कीदृशः द्वन्द्वसमासः अस्ति? वदन्तु। समाहारः अथवा इतरेतरयोगः? उच्चैः वदन्तु। आम, समाहार द्वन्द्वसमासः अस्ति। ईत् च ऊत् च पुनः एत् च इति ईदुदेत् एवं भवति खलु। एतस्य सन्धिं कुर्मः चेत् ईत् पुनः ऊत् पुनः एत् इति भवति ईदुदेत् इति। अस्तु, तर्हि ईत् ऊत् एत् च द्विवचनं। पुनः एतत् मया ह्यः अपि उक्तम् आसीत् यत् ईदुदेत् इति पदं विशेषणपदं भवति, पुनः द्विवचनम् इति विशेष्यं भवति अस्माकम्। अस्तु, कीदृशं पदमिदं? विशेषणपदं, पुनः विशेषणपदं, पुनः अयं विशेष्यः। अस्तु, अतः विशेषणं कस्य ग्राहकं भवति? तदन्तस्य ग्राहकं। आम्, केन सूत्रेण? येन विधिस्तदन्तस्य। आम्, येन विधिस्तदन्तस्य। तर्हि अस्य अर्थः भवति ईदन्तम् ऊदन्तम् एदन्तं च द्विवचनं। कः अर्थः भवति? ईदन्तम् ऊदन्तम् एदन्तं च द्विवचनम्। अथवा अस्माभिः एवम् उच्यते ईदुदेदन्तम्। ईदुदेदन्तम् इति वदामः पूर्वम्। अस्तु, ईत् ऊत् एत् अन्ते यस्य तत् ईदुदेदन्तम्। इदानीम् अत्र किमस्ति? ईदुदेदन्तम् इति वदामः चेत् अस्य अर्थः भवति ईदन्तं च ऊदन्तं च एदन्तं च। कथम् इति चेत् ईदुदेत् इति समस्तं पदमासीत् अस्माकम्। अस्तु, अत्र कः समासः अस्ति? ईदुदेत् इत्यत्र कः समासः? शीघ्रं वदन्तु। द्वन्द्वसमासः। अस्तु, पुनः ईदुदेत् इति द्वन्द्वस्य अन्तपदेन सह समासः कृतः। अस्तु, ईदुदेत् अन्ते यस्य इत्येवं समासः अस्ति इति तत् ईदुदेदन्तम्। पश्यन्तु, अत्र कुर्मः। अस्य विग्रहः भवति ईदुदेत्
अन्ते यस्य तत् तत् किम् ईदुदेदन्तम्। अस्तु, अत्र ईदुदेत् इति द्वन्द्वस्य अन्तपदेन सह समासः कृतः। तर्हि एकः नियमः भवति, द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते च श्रूयमानं पदं प्रत्येकम् असम्बध्यते। अत्र अस्माकं प्रयोजनं द्वन्द्वान्ते श्रूयमानं पदं प्रत्येकम् अभिसम्बध्यते इति अंशेन सह अस्ति। अस्तु, तर्हि अयम् अस्माकं द्वन्द्वसमासः। द्वन्द्वान्ते श्रूयमानं पदम् अन्तपदम्। अस्तु, ईदुदेत् अन्तम् इति उक्तं खलु। तो द्वन्द्वान्ते श्रूयमाणम् अन्तपदं प्रत्येकम् अभिसम्बध्यते इत्युक्ते एतत् द्वन्द्वान्ते श्रूयमाणम् अन्तपदं प्रत्येकम् इत्युक्ते अत्र ईद् अस्ति, उत् अस्ति, एत् अस्ति, प्रत्येकम् अभिसम्बध्यते। अतः ईदन्तम् ऊदन्तम् एदन्तं च इति अर्थः आयाति। स्पष्टः खलु? अस्तु, तर्हि न्यायस्य स्वरूपं किम् अस्ति इत्युक्ते पूर्णं स्वरूपम् अस्ति द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते च श्रूयमानं पदं प्रत्येकम् अभिसम्बध्यते। किन्तु अत्र द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते इत्यनेन अस्माकं कार्यं चलति। अतः ईदुदेदन्तम् इति आगतं खलु। एतत् विशेषणपदमस्ति, अतः ईदुदेदन्तम् इति अस्य अर्थः आगतः। पुनः ईदुदेदन्तं द्विवचनम् अस्यैव विशेषणमेतत्, अतः अनेन सह सम्बध्यते। ईदुदेदन्तं द्विवचनं पुनः प्रगृह्यम्। प्रगृह्यसंज्ञा तु अस्त्येव अस्माकं। तर्हि ईदुदेदन्तं द्विवचनं प्रगृह्यं भवति इति सूत्रार्थः आगच्छति। इदानीम् अस्य स्पष्टार्थं पश्यामः। एतत् मार्जयामि। ईदुदेदन्तं द्विवचनम् इति वाक्यांशः आगतः। ईदुदेदन्तं द्विवचनम्। अस्तु, तर्हि एतस्य कृते अस्माभिः लेखितुं शक्यते ईदन्तं द्विवचनम्, ऊदन्तं द्विवचनम्, पुनः एदन्तं द्विवचनम्। अस्तु, एतत् लिखितुं शक्यते। अतः ईदन्तं द्विवचनम्, ऊदन्तं द्विवचनम्, एदन्तं च द्विवचनं किं भवति? प्रगृह्यसंज्ञकं भवति इति सूत्रस्य अर्थः अस्ति। प्रगृह्यम्। अस्तु, प्रगृह्यम् अस्ति। इदानीम् ईदन्तं किम्, ऊदन्तं किम्, एदन्तं किम् इति अस्माभिः विचारणीयम्। ईदन्तम् इत्युक्ते दीर्घ ईकारः अन्ते यस्य। अस्तु, अथवा ईकारः अन्ते यस्य इति सामान्येन वदामः, तर्हि अपि दीर्घ ईकारः एव आगच्छति। अर्थात् ईकारः अन्ते यस्य, पुनः ऊकारः अन्ते यस्य, एकारः च अन्ते यस्य, तादृशं द्विवचनं भवतु। तादृशं द्विवचनं यस्य अन्ते ईकारः, ऊकारः अथवा एकारः वा अस्ति, तस्य का संज्ञा भवति? प्रगृह्यसंज्ञा भवति। अस्तु, एतावता स्पष्टं खलु? अस्तु, उदाहरणं पश्यामः। पश्यन्तु, यथा हरिशब्दं स्मरन्ति खलु? हरिशब्दं स्मरन्ति, तस्य रूपं कथं चलति? हरिः हरिहरयः। अस्तु, तर्हि हरि इति अस्ति। एतत् रूपं कुत्र आगच्छति? द्विवचने आगच्छति। अस्तु, तर्हि द्विवचनमिदं पुनः कीदृशमस्ति? अस्य अन्ते कः वर्णः अस्ति? ईकारः अस्ति। अस्तु,
तर्हि ईदन्तः अपि अस्ति, पुनः द्विवचनम् अपि वर्तते। अस्तु, तर्हि हरि इति पदं कीदृशं जातम्? ईदन्तं द्विवचनम्। अस्तु, ईदन्तं द्विवचनम् अस्ति, अतः अस्य का संज्ञा भविष्यति? प्रगृह्यसंज्ञा भविष्यति। अस्तु, तथैव ऊदन्तं द्विवचनं पश्यामः। गुरुशब्दस्य रूपं स्मरन्ति खलु? कथं चलति? आम्, तर्हि गुरु इति अस्ति खलु? गुरु, अस्य अत्र का विभक्ति वर्तते इत्युक्ते किं वचनम् अस्ति? प्रथमा विभक्ति द्विवचनम् अस्ति। अस्तु, द्विवचनेन अस्माकं प्रयोजनं द्विवचनं भवतु, कुत्रापि भवतु, द्विवचनं भवतु। पुनः कीदृशम् अस्ति? अन्ते कः वर्णः? ऊकारः। अस्तु, तर्हि ऊदन्तं द्विवचनम् अस्ति इति वक्तुं शक्यते। अस्तु, तर्हि अस्य का संज्ञा भविष्यति? प्रगृह्यसंज्ञा भविष्यति। पुनः एदन्तं द्विवचनं पश्यामः। लता शब्दं स्मरन्ति खलु? आम्, तर्हि लते इति रूपं भवति। किं रूपं भवति द्विवचने? लते इति रूपं भवति। अस्तु, अत्र द्विवचनम् अस्ति, पुनः अन्ते कः वर्णः? एकारः। अस्तु, तर्हि एदन्तं द्विवचनम् अस्ति खलु? अतः का संज्ञा भविष्यति? प्रगृह्यसंज्ञा भविष्यति। एवम् अस्माभिः तत्र ज्ञेयम्। अस्माभिः द्विवचनम् अपेक्षितं, किन्तु तादृशं द्विवचनम् अपेक्षितं यत्र अन्ते ईकारः, ऊकारः, एकारः वा भवतु। अस्तु, यथा अन्यान्यपि उदाहरणानि वयं द्रष्टुं शक्नुमः। यथा ईकारस्य उदाहरणानि, मतिशब्दस्य रूपं स्मरन्ति, मतिः मती इति। तत्रापि दीर्घ इकारः अस्ति खलु द्विवचने। तर्हि मति, कपि, बुद्धि इत्यादयः ये शब्दाः सन्ति ते ईदन्त द्विवचनान्त शब्दाः सन्ति, इत्युक्ते ईदन्त द्विवचन शब्दाः सन्ति। अतः तेषां का संज्ञा भवति? प्रगृह्य संज्ञा भवति। तथैव ऊदन्त द्विवचनस्य उदाहरणानि यथा गुरु अस्माभिः दृष्टं, तथैव विष्णु, शत्रु, मनु अथवा भानु, विधु इत्यादयः शब्दाः ये सन्ति ते ऊदन्त द्विवचनस्य उदाहरणानि सन्ति तानि। पुनः तेषां प्रगृह्य संज्ञा। तथैव एदन्त द्विवचनस्य लते, रमे आकारान्त स्त्रीलिङ्गं यत्किमपि अस्ति तत् प्रायः एतस्य आगच्छति। पुनः बालिके, पाचिके एतत् सर्वम् एदन्त द्विवचन शब्दः अस्ति। अतः एतेषां प्रगृह्य संज्ञा भवति। पुनः प्रगृह्य संज्ञानन्तरं किं प्रयोजनं यः अस्माभिः पठितम् आसीत्? वदन्तु, सम्यक् अस्ति? आम्, प्लुत प्रगृह्य अचि नित्यम् इत्यनेन किं कार्यं क्रियते? प्रकृतिभावः क्रियते। अस्तु, तर्हि एतावता प्रगृह्य संज्ञा इदुदे द्विवचनं प्रगृह्यम् इत्यनेन कस्य क्रियते इति ज्ञातं खलु? आम्, तर्हि इदानीम् उदाहरणं पश्यामः, प्रगृह्य संज्ञायाः प्रयोजनं पश्यामः। आम्, वदन्तु। आम्, आगच्छन्ति। तत्र द्विवचनम् अपेक्षितं, पुनः एकारः अन्ते अपेक्षितः। तिङन्त भवतु, सुबन्त भवतु, कस्यापि विभक्तेः भवतु, तेन प्रयोजनं नास्ति, किन्तु द्विवचनं भवतु, पुनः एदन्त भवतु, अथवा उदन्त ईदन्त च भवतु। अस्तु, तर्हि अस्य उदाहरणं पश्यामः। अत्र लिखितं ईदुदे द्विवचनं प्रगृह्यम्। पुनः अस्य अर्थं पश्यामः किञ्चित्। अत्र लिखन्ति ईदुदे दन्तम्। एतत् पदं कथम् आगतम् इति अस्माभिः ज्ञातं खलु? ईदुदे दन्तं, पुनः द्विवचनं प्रगृह्यं स्यात्। अत्र पदान्तरं नास्ति एव, सूत्रे एव सर्वमपि पदं पठितम् अस्ति। ईदुदे दन्तं द्विवचनं प्रगृह्यं स्यात् इत्युक्ते ईदन्तम्, ऊदन्तम्, एदन्तं च द्विवचनं प्रगृह्य संज्ञकं भवति।
पुनः उदाहरणं पश्यामः। अस्य उदाहरणम् अस्ति हरि पुनः एतौ। अत्र हरि इत्यस्य का संज्ञा भवति? प्रगृह्यसंज्ञा भवति। अस्तु, एतत् प्रगृह्यम्। पुनः द्विवचनस्य प्रगृह्यसंज्ञा। इदानीं पश्यन्तु, इदानीं सामान्येन पश्यामः, पुनः कश्चन विशेषः अत्र चर्चनीयः अस्ति। हरि इति प्रगृह्यसंज्ञकः, पुनः एतौ। एतौ इत्यत्र एकारः अच् अस्ति वा? अच् अस्ति खलु, अतः अच् लिखामः। अच् अस्ति। प्रगृह्यसंज्ञकानन्तरम् अच् अस्ति चेत् किं भविष्यति? प्रकृतिभावः। केन सूत्रेण? प्लुतप्रगृह्या अचिनित्यम्। प्रगृह्या अचिनित्यम्। अस्तु, प्रकृतिभावः भवति चेत् किं कार्यं भविष्यति? अत्र सन्धिकार्यं न भविष्यति। तर्हि रूपं किं निष्पत्स्यते? हरि एतौ। अस्तु, एतत् रूपम् आयास्यति अस्माकं। पुनः पश्यामः, हरि एतौ। अस्तु, अत्र सन्धिकार्यं न भविष्यति, एवम् एव अस्य प्रयोगः करिष्यते। पुनः अस्ति विष्णु इमौ। विष्णु इमौ। अत्र पश्यन्तु, पूर्वम् अत्र हरि एतौ इत्यत्र किमपि कार्यं प्राप्तम् आसीत्। किं कार्यं प्राप्तम् आसीत्? यण् सन्धिः प्राप्ता आसीत्। पुनः यण् सन्धिः न भवति। कुतः इति चेत् प्लुत प्रगृह्या अचिनित्यम् इति विशेषविधानम् अस्ति। अत्र अस्माभिः बहुभिः लेखने त्रुटिः क्रियते। अत्र सावधानतया लेखनं करणीयम्। अस्तु, यत्र वयं द्विवचनान्त ईकार द्विवचनशब्दस्य अस्माभिः प्रयोगः करिष्यते, इत्युक्ते ईदन्त द्विवचनं भवतु, ऊदन्त द्विवचनं, एदन्त द्विवचनं वा, तत्र यदि अच्परे अस्ति चेत् सन्धिकार्यं न भविष्यत्येव, कदापि न भविष्यति। यतोहि ईदूदे द्विवचनं प्रगृह्यम् इत्यनेन प्रगृह्यसंज्ञा, पुनः प्लुतप्रगृह्या अचिनित्यम् इति अत्र नित्यम् इति पदं दत्तमस्ति, वैकल्पिकमपि नास्ति। अतः नित्यमेव तत्र सन्धिकार्यं न करणीयं, सावधानतया। अतः विष्णु इमौ। पुनः अत्र किं कार्यं प्राप्तमस्ति? किं कार्यं प्राप्यते अत्र? इगो यणचि। अस्तु, इगो यणचि। किन्तु यणकार्यम् अत्र भविष्यति वा? किमर्थं न भविष्यति? अस्तु, किमर्थं न भविष्यति? यतोहि विष्णु इत्यत्र द्विवचनस्य प्रगृह्यसंज्ञा वर्तते। अस्तु, तर्हि प्लुतप्रगृह्या अचिनित्यम् इत्यनेन नित्यमेव प्रकृतिभावः भविष्यति खलु। अतः एतदेव रूपम् अस्माभिः प्रयोक्तव्यं, विष्णु इमौ। स्पष्टं खलु? अतः द्वितीयम् उदाहरणं विष्णु इमौ। पुनः तृतीयम् उदाहरणम् अत्र दत्तं, गंगे अमु। गंगे पुनः अमु। अत्र कस्य विषयः आगच्छति वदन्तु? एकारानन्तरम् अच। आम्, एचो अयवायावः इत्यस्य। किन्तु एचो अयवायावः इत्यस्य प्रवृत्तिः न भविष्यति। किमर्थम्? प्रगृह्यसंज्ञा जाता चेत् प्लुतप्रगृह्या अचिनित्यम् इत्यनेन नित्यम् एव प्रकृतिभावः भविष्यति। अस्तु, स्पष्टं खलु? स्पष्टमस्ति? कश्चन प्रश्नः अस्ति चेत् पृच्छन्तु, नो चेत् अग्रे चलामः। आं वदन्तु, किञ्चित् उच्चैः वदन्तु। किमिति? किञ्चित् उच्चैः वदन्तु कृपया। एङ्गपदान्तादति आं, तदपि प्राप्तमस्ति। पदान्तात्
एङात् अत्परे अस्ति, अत्रापि गङ्गे इति पदम् अस्ति। अस्तु, एङापदान्तादति इत्यपि प्राप्तमस्ति, किन्तु तत्सर्वं प्रबाध्य किं भविष्यति, प्लुत प्रक्रिया अचि नित्यम् इत्यनेन नित्यम् एव अत्र प्रकृतिभावः भविष्यति। अस्तु, स्पष्टं खलु? हरि ओम्। आम् शेखर जी। एङापदान्तादति इति सूत्रम् अत्र किमर्थं न प्रवर्तिष्यते? एतदर्थं न प्रवर्तिष्यते यतोहि गङ्गे इत्यस्य एतत् द्विवचनम् अस्ति खलु, एदन्त द्विवचनम् अस्ति। इदानीम् अस्माभिः पठितम् एकारान्त द्विवचन शब्दस्य प्रगृह्य संज्ञा भवति। पुनः संधि विधायकं प्रगृह्य संज्ञायां किं कार्यं, प्लुत प्रगृह्या अचि नित्यम् इत्युक्ते नित्यम् एव प्रगृह्य संज्ञकानन्तरं यदि अच अस्ति चेत् नित्यमेव प्रकृतिभावः एव भविष्यति। नित्यं प्रकृतिभाव इत्युक्ते सति एव संधिकार्याणां निवृत्तिः भवति। स्पष्टं खलु? तर्हि अशुद्धम् अस्ति, अशुद्धम् अस्ति, तस्य संज्ञानं नास्ति, एतदर्थम् अज्ञात्वा कृतम् इति वक्तुं शक्यते। पुनः एतदेव करणीयं, द्विवचने कदापि संधिकार्यं न करणीयम्। अस्तु, एतत् अस्माभिः अवधेयम्। बहूनां त्रुटिः भवति अत्र। यद्यद् वयं पठामः तद् आचरणे द्रष्टव्यं, कुत्र कुत्र अस्माभिः दोषः क्रियमाणः, पुनः तदाधारेण कश्चन अभ्यासः करणीयः। अस्तु, एतत् श्रमसाध्या भवति विद्या, पुनः समयसाध्या भवति, अतः शनैः शनैः एतत् अस्माकं लेखनक्रमे अवश्यम् आगमिष्यति इति मे मतिः। अस्तु, इदानीं कश्चन विशेषः विचारः अत्र प्रस्तूयते। अत्र उक्तं, पश्यन्तु, अत्र किम् उक्तम्, ईदन्तं द्विवचनं, द्विवचनम् उक्तं, पुनः ईदन्तम् उक्तम्। अस्तु, हरि शब्दः अस्ति, हरि शब्दः अस्ति, किन्तु एतत् सुऔजस्, अग्रे वयं पठिष्यामः, एतत् सुऔजस् अम् औजस् एतत् सूत्रम् अस्ति, 21 प्रत्ययाः तत्र, तेन औ इत्यस्य द्विवचन संज्ञा क्रियते। पश्यन्तु, सु औ जस् एवं भवति। अग्रे यद्यपि वयं विस्तृततया पठिष्यामः, किन्तु अन्तादिवच्च इति सूत्रम् अस्माभिः पठितम् अस्ति। पुनः एतत् किञ्चित् ज्ञात्वा वयम् अवगन्तुं शक्नुमः। पुनः अम् औट्, अतः द्विवचन संज्ञा तेषाम् एतेषां प्रत्ययानां भवति, यद्यत् प्रत्ययः अत्र अस्ति, या प्रत्ययः। अस्तु, तर्हि द्विवचन संज्ञा एतेषां भवति। अत्र किम् उक्तं, द्विवचनम् ईदन्तं द्विवचनम्, ईदन्तं द्विवचनम् उक्तम्, ईदन्तं द्विवचनम्। अस्तु, हरि इति शब्दः ईदन्तं तु अस्ति एव, किन्तु द्विवचनं किम् अत्र औ भवति। अत्र हरि शब्दः भवति, पुनः औ अस्ति। अत्र पूर्वसवर्ण दीर्घः भवति। पूर्वसवर्णः अस्माभिः पठितः खलु, पूर्वसवर्ण कथं भवति इति अस्माभिः पठितं खलु, पठितं खलु। पूर्वसवर्णं केन क्रियते सूत्रेण, किं सूत्रमस्ति, सामान्येन एङपदान्तादति। तर्हि अत्रापि अत्र केवलम् अस्माभिः पूर्वरूपम् अवगन्तव्यम्। पूर्वसवर्ण दीर्घः भवति अत्र, इत्युक्ते पूर्वरूपं तु भवति, किन्तु कीदृशं भवति, पूर्वं यः वर्णः अस्ति, पूर्वम् इकारः अस्ति, पुनः औकारः अस्ति, अत्र पूर्वसवर्ण दीर्घः इत्युक्ते पूर्वसवर्णः भविष्यति, किन्तु पूर्वसवर्ण दीर्घः भविष्यति। तर्हि पूर्वं किम् अत्र, इकारः अस्ति, अस्य सवर्ण दीर्घः कः, दीर्घ इकारः। अस्तु, तर्हि अनयोः स्थाने पूर्वसवर्ण दीर्घः भवति चेत् कः आदेशः, ईकारः। अस्तु, यतोहि पूर्वसवर्ण एकादेशः भवति। अस्तु, अतः इ औ इत्यस्य
इत्यनयोः स्थाने पूर्वसवर्ण दीर्घ ईकारः भवति अत्र। इदानीं पश्यन्तु, द्विवचनं तु अस्माकम् औ आसीत्, अतः किं रूपं भवति? हरि इति रूपं भवति। अस्तु, अत्र ईकारः तु द्विवचनं नास्ति, द्विवचनं तु औ आसीत् खलु, औ एव अस्ति, अत्र ईकारः द्विवचने नागच्छति। अतः द्विवचनम् ईकारः नास्ति, अयम् ईकारः द्विवचनं नहीं। अस्तु, द्विवचनं नास्ति एतत्, किन्तु द्विवचनं किम्? एतत् द्विवचनं वर्तते। किन्तु अत्र ईकारः द्विवचनम् इति अस्माभिः व्यवह्रियमाणः अस्ति। कथम् इति चेत् अस्माभिः अन्तादिवच्च इति सूत्रं पठितम्। अन्तादिवच्च इति सूत्रस्य कः अर्थः भवति? पूर्वस्य परस्य आदिवत्। अस्तु, तर्हि अयम् एकादेशः परस्य आदिवत् भवति चेत् किं रूपं भविष्यति अस्य? परस्य आदिवत् अस्ति इत्युक्ते औकारे यः धर्मः अस्ति सः अत्र आयास्यति इति अस्माभिः चर्चितमासीत् खलु। तत्र अन्तादिवच्च इत्यत्र अन्तादिवच्च इत्यनेन भावद्वयं क्रियते, पूर्वान्तवद् भावः क्रियते, परादिवद् भावः क्रियते इति मया ज्ञापितमासीत्। अत्र परादिवद् भावं कुर्मः चेत् औ इत्यत्र द्विवचनत्वम् अस्ति। औ इत्यत्र किम् अस्ति? द्विवचनत्वम् अस्ति। तर्हि परादिवद् भावेन एष य ईकारः अस्ति, अत्रापि द्विवचनत्वम् आयास्यति। अस्तु, एवमेव सर्वत्र अस्माभिः अवगन्तव्यम्। सम्यक् अस्ति? किञ्चित् स्पष्टं खलु? एतद् विचारयामः चेत् इतोपि स्पष्टं भविष्यति। पश्यन्तु, औ इति द्विवचनम्, इ इति द्विवचनं नास्ति, किन्तु हरि इति ईदन्त द्विवचन शब्दः अस्ति इति अस्माभिः उद्यमानम् अस्ति। तर्हि इ इत्यस्य द्विवचनत्वम् अपेक्षितम्। अस्तु, तर्हि इ इत्यत्र द्विवचनत्वं कथम् आनीयते? अन्तादिवच्च इति सूत्रेण। अन्तादिवच्च इति सूत्रेण। पुनः कथम् आनीयते? अन्तादिवच्च इत्यत्रापि पूर्वांशवद् भावः परादिवद् भावश्च क्रियते, अतः परादिवद् भावेन अस्तु, परादिवद् भावेन अत्र द्विवचनत्वम् आनीयते ईकारे। अस्तु, सम्यक् अस्ति? इदानीम् अग्रे चलामः। एतस्य प्रयोजनं तु किं भगिनि? कस्य प्रयोजनम्? एतस्य हरि इति द्विवचनं नास्ति इति भवती दर्शितवती खलु? आम्, इत्युक्ते पश्यन्तु, शास्त्रे किम् अस्ति? शास्त्रे यस्य या संज्ञा कृता, सु औ जस् अम् औट् शश् इत्यत्र औ औट् पुनः भ्याम् इत्यादयः ये प्रत्ययाः सन्ति, एतेषां द्विवचन संज्ञा क्रियते। ईकारस्य क्वापि द्विवचन संज्ञा नोक्ता, किन्तु अस्माभिः किम् उच्यते अत्र? ईदन्तं द्विवचनम् इत्युक्ते अयमेव ईकारः द्विवचनम् अपि अस्ति। तदानीम् एव तु पश्यन्तु, हरि इति अस्ति, हरि इत्यत्र ह र पुनः इ, एतद् ईदन्तं तु अस्ति इति स्पष्टम्। अस्तु, ईदन्तम्। अस्तु, हर इति तु द्विवचनं भवितुं नार्हति, यतोहि द्विवचन संज्ञा कस्य? प्रत्ययस्यैव अस्ति। अस्तु, द्विवचन संज्ञा कस्य भवति? एतत् तु प्रातिपदिकम् अस्ति खलु, पुनः प्रत्ययः अस्ति, द्विवचन संज्ञा प्रत्ययस्यैव भवति। अस्तु, तर्हि द्विवचने प्रत्ययः आनेतव्यः चेत् हरि शब्दात् वयम् औ इति द्विवचनम् आनयामः। अस्तु, यतोहि शास्त्रेण औ इत्यस्यैव द्विवचन संज्ञा कृता, किन्तु पूर्वसवर्ण दीर्घानन्तरम् इ औ इत्यनयोः स्थाने इ जातः। तर्हि अयम् ईकारः कथं द्विवचनं भवति? ईकारः
पदेन एवं प्रकारेण प्रामाणिकतया ईकारं द्विवचनम् अस्ति ईकारः द्विवचनम् अस्ति इति अस्माभिः उच्यते व्याकरणशास्त्र प्रमाणेन। अस्तु, एतदेव प्रयोजनम् आसीत् एतस्य। पुनः प्रगृह्यसंज्ञाविधायकम् एकं सूत्रं जातम्, इदानीं द्वितीयं सूत्रमपि प्रगृह्यसंज्ञाविधायकम् एव आगच्छति। तच्च अस्ति अदसो मात् इति। किं सूत्रमस्ति? अदसो मात् इति। एतत् प्रगृह्यसंज्ञायाः एकं भवन्तः लेखनस्थलं निश्चिनुवन्तु। तत्र प्रगृह्यसंज्ञा पुनः कस्य कस्य प्रगृह्यसंज्ञा इति लिखन्तु, तर्हि सौकर्यं भविष्यति कालान्तरे। अस्तु, तर्हि द्वितीयं सूत्रमस्ति अस्माकम् अदसो मात् इति। अदसो मात्। अस्तु, अत्र पदद्वयम् अस्ति। अदसो मात् इति सूत्रम् एतदपि प्रगृह्यसंज्ञामेव करोति। अत्रापि प्रायः इदुदे द्विवचनं प्रगृह्यम् इत्यतः एव प्रगृह्यम् इति पदम् अनुवर्तते। आम्, पश्यन्तु, इतः पूर्वम् एतस्य संख्यां पश्यामः चेत् अदसो मात् इत्यस्य संख्या साक्षात् अनन्तरम् एव अस्ति। अस्तु, इदुदे द्विवचनं प्रगृह्यम् इत्यस्य संख्या अस्ति प्रथमाध्यायस्य प्रथमपादस्य 11 सूत्रमिदम्। अस्तु, पुनः अदसो मात् इति 12 सूत्रम् अस्ति। अतः साक्षात् अनन्तरमेव अदसो मात् इति अस्ति। अत्र पूर्वं पश्यामः, अत्र पदद्वयम् अस्ति। अदस इति षष्ठ्यन्तं पदमस्ति, पुनः मात् इति पञ्चम्यन्तं पदमस्ति। अस्तु, अत्र उभयत्र कश्चन विशेषः अस्ति यः अस्माभिः विभक्तिविषये न चर्चितः अस्ति। अस्तु, तर्हि पूर्वं पश्यामः, ईदुदे द्विवचनं प्रगृह्यम् इत्यतः ईदुदे द्विवचनम्। प्रगृह्यम् इति सूत्रात् इत्यतः प्रगृह्यम् इति अनुवर्तते। पुनः ईदूत् इति पदम् अनुवर्तते। अत्र कश्चन विशेषः अस्ति, एषः अपि व्याख्यानक्रमे अस्माभिः ज्ञास्यते। इदानीम् ईदूत् इत्येव अनुवर्तते। यदा अदसो मात् इति अस्ति तदा ईदूत् अनुवर्तते, पुनः प्रगृह्यम् अनुवर्तते। अस्तु, तर्हि प्रगृह्यम् इति संज्ञाबोधकं पदं भवति अत्रापि। एवं प्रकारेण एतानि पदानि अस्माकं पार्श्वे आगतानि। अस्तु, ईदूत्, अदसः, मात्, पुनः प्रगृह्यम्। अस्तु, अदसः इत्यत्र षष्ठी विभक्तिः अस्ति। अत्र अवयव षष्ठी वर्तते, इत्युक्ते अवयवार्थे षष्ठी वर्तते। अवयवः नाम किम्? अस्य अंशाः। इत्युक्ते यथा अहं वदामि हस्तः अस्ति, अंगुली अस्य अवयवः, पार्ट्स् यदा वदामः पार्ट्स्, तर्हि अवयवः पार्ट्स् भवन्ति। अतः तस्मिन् एव अर्थे अवयव षष्ठी अस्ति अत्र। अदस इत्युक्ते अदस शब्दावयवः इति अर्थः आगच्छति। अत्र अवयव षष्ठी अस्ति। अस्तु, तर्हि अस्य अर्थः भवति अदस शब्दावयवः। अदस शब्दावयवः। अस्तु, अयम् अर्थः अस्य आगच्छति अदसः इत्यस्य। किमर्थं? यतोहि अत्र षष्ठी अवयवार्थे वर्तते, अतः अदस शब्दावयवः। अस्तु, पुनः मात् इति अस्ति। मात् इत्यत्रापि पंचमी विभक्तिः या अस्ति सा एका दीर्घयोगलक्षणा पंचमी भवति। तत् सूत्रम् अस्ति अन्यारादितरर्थे दिक्शब्दान् चूत्तरपदात् जाहियुक्ते।
तेन उच्यते इत्युक्ते अत्र दिक् शब्द इत्यंशेनैव अस्माकं प्रयोजनमस्ति। एतावदेव इदानीम् अवगच्छन्तु। पुनः एतस्य विशदचर्चा कारकप्रकरणे अस्माभिः करिष्यते। अस्तु, तर्हि दिक् शब्द योगे पञ्चमी भवति। सा एव दिग्योगलक्षणा पञ्चमी अत्र उक्ता व्याख्यासु। तर्हि मात् इति दिग्योगलक्षणा पञ्चमी अस्ति चेत् मात् इत्यस्य कुर्मः। अत्र दिग्योगलक्षणा पञ्चमी। दिग्योगलक्षणा पञ्चमी इति एवमेव लिखामि। अस्तु, तर्हि दिग्योगलक्षणा पञ्चमी अस्ति। अतः मात् इति पदं दृष्ट्वा परे इति पदम् आगच्छति। किं पदम् अध्याह्रियते? अध्याहारः क्रियते। यतोहि दिग्योगलक्षणा पञ्चमी दिशावाचक शब्दस्य योगे एव भवति, अतः तस्य शब्दस्य अध्याहारः अत्र क्रियते। अस्तु, तर्हि मात् परे, मकारात् परे, मात् परे इति आगतः। अतः अत्र ईदुदेत् इति अनन्तरं कुर्मः। ईदुदेत् अत्र त्यजन्तु। अस्तु, तर्हि मकारात् परे, मात् परे इत्युक्ते मकारात् परे इत्यर्थः आगच्छति। पुनः अदसः मात्, एतद्द्वयं योजयामः चेत् अदश शब्दावयव मकारात् परे इत्यर्थः आगच्छति। अदसः मात् इत्यस्य अदसः मात् इत्यस्य एवं कः अर्थः आगच्छति? एतत् कुर्मः चेत् अदश शब्दावयव मकारात् परे, एष अर्थः अत्र आगच्छति। किञ्चित् धैर्येण पश्यन्तु। अदस शब्दावयव मकारात् परे। अस्तु, अयमर्थः कस्य आगतः? अदसः मात् इत्यस्य। पुनः अदस शब्दावयव मकारात् परे ईदूत् इति अत्र सम्बध्यते। किं सम्बध्यते? मकारात् परे ईदूत् इत्यनयोः प्रगृह्य संज्ञा भवति। अस्तु, इत्युक्ते मकारात् परे ईकारस्य ईदूत् उक्तं चेत् ईदूत् इति ईत् च उत् च अस्ति खलु। अतः अदस शब्दावयव मकारात् परे ईकारस्य उकारस्य च इति वक्तुं शक्यते, प्रगृह्य संज्ञा भवति। अस्तु, अदस शब्दावयव आं वदन्तु। आं पश्यन्तु, एकार विषये इत्युक्ते यदा वयं वदामः अदस शब्दावयव मकारात् परे, तर्हि अदस शब्दावयव मकारात् परे कदापि एकारः न लभ्यते। अतः यदा अदसः मात् इति अस्ति तर्हि एत् इत्यस्य सम्बन्धः न भवति। किन्तु सामान्येन अदस शब्दावयव यदा वदामः तर्हि एत् इत्यपि सम्बध्यते इति इदानीं विचारयिष्यते। अस्तु, पश्यन्तु। इदानीं यदा वयं वदामः अदश शब्दावयव मकारात् परे, तर्हि मकारात् परे कदापि एकारः नास्ति। अदस शब्दस्य रूपाणि पश्यामः चेत् तत्र क्वापि एदन्तं रूपं नागच्छति। एतस्य रूपम् अस्माभिः द्रष्टुं शक्यते। पश्यन्तु, पुल्लिङ्गे अस्य रूपं चलति असौ अमु अमि। एतस्य रूपस्य कथं सिद्धिः इति तु वयम् अनन्तरं द्रक्ष्यामः अजन्तपुल्लिङ्गप्रकरणे। किन्तु इदानीम् अस्माकं प्रयोजनं किम् अस्ति? अदस शब्दावयवः मकारः भवतु, पुनः तदनन्तरम् ऊकारः भवतु अथवा ईकारः भवतु चेत् तस्य का संज्ञा? प्रगृह्य संज्ञा भवति। प्रगृह्य संज्ञा भवति। इदानीं पश्यामः, पुल्लिङ्गे अदस शब्दस्य पुल्लिङ्गे प्रथमा द्विवचने किं रूपं भवति?
अमु इति रूपं भवति। अमु। अस्तु। अतः अत्र अदस् शब्दः अस्ति। अदस् शब्दस्यैव रूपमिदं। पुनः अदस् शब्दः अयमस्ति अमु इति वक्तुं शक्यते खलु। अस्त्येव अमु इति अदस् शब्दः अस्ति। पुनः अदस् शब्दावयवः मकारः अस्ति खलु। अत्र के अवयवाः सन्ति अदस् शब्दस्य पश्यन्तु। अ इत्यपि अदस् शब्दस्य अवयवः, म इत्यपि, उ इत्यपि। अस्तु, तर्हि अदस् शब्दावयवः मकारः अस्ति। तर्हि अदस् शब्दावयवः मकारः अपेक्षितः। एतत् लब्धम् अस्माभिः, सम्प्राप्तः मकारः। अस्तु, पुनः किम् अपेक्षितम्? अदस् शब्दावयवः यः मकारः तस्मात् परे ईकारः अथवा उकारः अपेक्षितः। अतः अदस् शब्दावयवः मकारात् परे अत्र किम् अस्ति? उकारः अस्ति। अस्तु, अतः अदस् शब्दावयवः मकारात् परे उकारः लब्धः। कुत्र? अमु इत्यत्र। अतः अस्य का संज्ञा भविष्यति? प्रत्ययसंज्ञा भविष्यति। अस्तु, अमु इत्यस्य प्रत्ययसंज्ञा भविष्यति। पुनः पश्यामः, अस्यैव पुल्लिङ्गे बहुवचने किं रूपं भवति? अदस् शब्दस्य अमि इति रूपं भवति। अत्रापि अदस् शब्दावयवः मकारः अस्ति खलु। मकारः अस्ति। पुनः मकारात् परे कः वर्णः अस्ति? ईकारः। अस्तु, तर्हि अदस् शब्दावयवः मकारात् परे ईकारः वर्तते। अतः अस्य का संज्ञा भविष्यति? प्रत्ययसंज्ञा भविष्यति। एतदेव उच्यते अदसो मात् इति सूत्रेण। अदस् शब्दावयवः यदा मकारः तस्मात् परे ईकारः अथवा ऊकारः, तर्हि तस्य प्रगृह्यसंज्ञा भविष्यति। अस्तु, अत्र पश्यामः चेत् अदस् शब्दस्य पुल्लिङ्गे प्रथम द्विवचने बहुवचने च पुनः द्वितीय द्विवचने अपि अमु इति रूपं भवति। अतः तत्रापि प्रगृह्यसंज्ञा भविष्यति। अन्यत्र क्वापि अदस् शब्दावयवः मकारात् परे ऊकारः अस्ति। अस्तु, अत्र पश्यामः। अत्र आक्षेपः भवितुम् अर्हति यत्र अमून् इति भवति खलु द्वितीयः बहुवचने अमून्। पश्यन्तु, एषः विषयः स्पष्टः। इदानीं काचित् चर्चा क्रियते। यतोहि किं भवति, इदानीम् अध्ययनकाले कदाचित् वयं न चिन्तयामः, किन्तु यदा विचारं कुर्मः तर्हि एतत् अस्माकं बुद्धौ आगच्छति यत् अमून् इति अस्ति खलु। अत्रापि अदस् शब्दावयवः मकारः वर्तते। मकारः अस्ति। मकारात् परे कः वर्णः? ऊकारः। अतः अत्र प्रगृह्यसंज्ञा किमर्थं नोक्ता? प्रश्नः भवति खलु। किमिति? अन्ते नास्ति, किन्तु अदसुमात् इत्यत्र एतत्तु नोक्तम्। अदस् शब्दावयवः मकारः भवतु, पुनः अन्ते एव उकारः अथवा इकारः, एतत् क्वापि उक्तं वा? नोक्तं खलु। नहीं, अदसुमात् इति द्विवचनं नापेक्षते। द्विवचनं नापेक्षितम् अदसुमात् इत्यस्य कृते। अस्तु, एदुदे द्विवचनं प्रगृह्यम् इत्येव सूत्रं द्विवचनम् अपेक्षते। पुनः अदस् शब्दावयवः मकारात् परे यदा ईकारः ऊकारः वा अपेक्षितः तत्र वचनसम्बन्धः नास्ति। इत्युक्ते अत्र द्विवचनं न सम्बध्यते। पुनश्च अन्त इत्यपि न सम्बध्यते कुतश्चिदपि। अतः अत्र किमर्थं प्रगृह्यसंज्ञा न जाता इति बहूनाम् आक्षेपः भवितुम् अर्हति। तर्हि तस्य एतत् उत्तरं दातव्यं, या संज्ञा सा फलवती। अस्तु, इति नियमः अस्ति कश्चन व्याकरणशास्त्रे। इत्युक्ते या कापि संज्ञा क्रियते तस्य किमपि फलम् अस्ति चेदेव संज्ञा क्रियते। अस्तु, पुनः अत्र यदि वयं प्रगृह्यसंज्ञां कुर्मः
चेत् प्रकृतिभावः प्रगृह्यसंज्ञायाः एकमेव फलं प्रायः प्रकृतिभावविधानम्। अस्तु, अत्र यदि प्रगृह्यसंज्ञां कुर्मः, अत्र अच यदि भवति चेदपि प्रगृह्य अनन्तरम् अस्ति वा? प्रगृह्य तु अयमस्ति, अयं प्रगृह्य अस्ति खलु, किन्तु प्रगृह्यानन्तरम् अच अस्ति चेदेव प्रकृतिभावः। अस्तु, मध्ये यदि प्रगृह्यसंज्ञा भवति चेदपि व्यवधानकारणात् क्वापि प्रकृतिभावः न प्राप्नोति। सम्यक् अस्ति। अतः मध्ये प्रगृह्यसंज्ञाविधानस्य फलं न लभ्यते। अतः या संज्ञा सा फलहति इति वचनबलेन अत्र प्रगृह्यसंज्ञा न क्रियते। अस्तु, सम्यक् अस्ति, स्पष्टं खलु? अस्तु, तर्हि अदसो मात् इति सूत्रम् अस्माभिः प्रगृह्यसंज्ञा विधायकं सूत्रं पठितं। पुनः अत्र एकः विचारः कृतः सूत्रकारेण, इत्युक्ते ग्रन्थकारेण विचारः प्रस्तुतः अस्ति यत् अदसशब्दावयवः मकारः भवतु इति भवता उक्तम्। अदसशब्दावयव मकारात् परे ईकारः अथवा उकारः भवतु इति उक्तं खलु। अत्र मात् इति विशेषणं यद् दत्तं तस्य किं प्रयोजनं? यतोहि अदसशब्दस्य वयं रूपाणि पश्यामः चेत् तत्र सर्वत्र मकारानन्तरम् एव ईकारः अथवा उकारः अस्ति, यत्र कुत्रापि अस्ति अन्ते एव प्रयोजनम्, अतः अन्ते एव क्रियते इति अस्माभिः ज्ञातम्। इदानीं पुनः पश्यामः किं किं रूपम् अस्ति। अमु अस्ति, अमि अस्ति, पुनः एतदेव अमु इति रूपं द्वितीया विभक्तौ अपि अस्ति द्विवचने। अस्तु, पुनः एतत् नपुंसकलिङ्गे पश्यामः चेत् तद्वदेव प्रथमा द्विवचने द्वितीया द्विवचने अमु इति भवति। पुनः स्त्रीलिङ्गे पश्यामः चेदपि एतदेव अमु इति रूपं भवति। अतः मकारात् परे एव सर्वत्र ऊकारः अथवा ईकारः मिलति खलु। सम्यक् अस्ति। ईकारः, अस्तु, मकारात् परे एव सर्वत्र ऊकारः अथवा ईकारः अस्ति। अतः अत्र अदश शब्दावयवः मकारात् परे ईकारः अथवा उकारः किमर्थम् उक्तम् इत्युक्ते केवलम् अदश शब्दावयवः ईकारः अथवा उकारः इति वदन्ति चेदपि अमु अमि इत्यस्यैव प्रगृह्यसंज्ञा प्राप्ता। सम्यक् खलु? सम्यक् अस्ति। अतः मात् इति विशेषणं किमर्थं दत्तम् इति प्रश्नः भवति। तर्हि अस्य उत्तरं वदन्ति अमुके अत्र इति उत्तरं दत्तम्। एतस्य किं प्रयोजनम् इति पश्यामः। किम् अस्ति? अमुके अत्र, अमुके इति प्रयोगं दर्शयति इति। अस्तु, अमुके इत्यत्र अदसशब्दः अस्ति। अस्तु, अदसशब्दः अस्ति। अत्र अकच् प्रत्ययः भवति। अस्तु, अव्यय सर्वनाम्नाम् अकच् प्राक्तेः स्वार्थे एव इत्युक्ते यः अर्थः अदसशब्दस्य स एव अकच् विशिष्टस्य अदस् इत्यस्य भविष्यति। प्राक्तेः अत्र टी संज्ञा कस्य भवति इति वदन्तु। अस इत्यस्य टी संज्ञा अस्ति। अस्तु, पुनः अद् अस्ति। अत्र उच्यते अकच् इति प्रत्ययः अकच् प्राक्तेः इत्युक्ते टी संज्ञकात् पूर्वं भवति। अतः अत्र अकच् भविष्यति। अस्तु, पुनः अत्र चकारस्य इति संज्ञा खलु। केन सूत्रेण? फलन्त्यं। किमर्थं? यतोहि अकच् इति प्रत्ययः अस्ति, उपदेशः भवति, च इत्यस्य इति संज्ञा अक् अवशिष्यते। मेलयामः चेत् अदकस्। अस्तु, पुनः जस् विभक्तिः आगच्छति अत्र बहुवचने जस्। अस्तु, एतस्य विशदं विवेचनं यद्यपि अनन्तरं करिष्यते प्रसङ्गानुसारं, किन्तु इदानीं सामान्यप्रक्रियां पश्यन्तु। अस्तु, अधकस् अस्ति
अस्ति, पुनः जस् अस्ति। पुनः एकं सूत्रम् अस्ति त्यदादिनामः। त्यदादिगणे अदसशब्दस्य पाठः वर्तते। अतः त्यदादिनामः इत्यनेन अस्य अकारः भवति अन्तस्य। पुनः अदग अ, पुनः अतो गुणे इति सूत्रम् अस्ति। अतो गुणे इत्यनेन पररूपं क्रियते। अतः क इत्यत्र यः अकारः पुनः अ इत्यत्र यः अकारः मिलित्वा अकारः भवति। अस्तु, एतद् अनन्तरम् अत्र कुर्मः। अत्र अदक इति पररूपानन्तरं भवति। पुनः जस् विभक्तिः अस्ति, एकं सूत्रम् अस्ति जसः षि इति। अतः जस् इत्यस्य षि आदेशः भवति। अस्तु, अत्र शकारस्य एक संज्ञा भविष्यति, केन सूत्रेण? लशक्वतद्धिति इत्यनेन। अस्तु, पुनः इ अवशिष्यते। आदक, पुनः एकं सूत्रम् अस्ति, क्षन्तव्यं मध्ये अहं त्यक्तवती। एकं सूत्रम् अस्ति अदसो सेर् दादु दोमः इति सूत्रम् अस्ति। तत्र उत्वमपि करोति मत्वमपि करोति। अतः तेन द इत्यस्य मु इति भवति। मु। अस्तु, तर्हि अमुक पुनः इ। अत्र का सन्धिः भविष्यति वदन्तु? ककारानन्तरम् अकारः अस्ति। आं वदन्तु। गुणसन्धिः केन सूत्रेण? आद्गुणः। तर्हि कः गुणः भविष्यति अत्र? एकारः। तर्हि अमुके इति रूपं भवति। अत्र पश्यन्तु, अत्र एकः प्रश्नः इदानीं कृतः आसीत्, ईत् ऊत् इति आगच्छति, एत् न आगच्छति वा? तर्हि मात् किम् इत्यस्य प्रयोजनं यद् दत्तं, तर्हि अदसशब्दावयवः मकारः न अपेक्षितः। यदि मकारः न भवति चेत् प्रदर्शयन्ति किं भविष्यति? तर्हि मात् इत्यस्य सम्बन्धः नास्ति चेत् एत् इत्यपि सम्बध्यते। अस्तु, ईत् ऊत् पुनः एत् अपि सम्बध्यते। यतोहि अदसशब्दावयव मकारात् परे एकारः न मिलति, किन्तु अदसशब्दावयवः एकारः मिलति। अतः यदा मात् इति विशेषणं नास्ति, मात् इत्यस्य प्रयोजनं वर्णयन्ति, अतः मात् अभावे किं भविष्यति इत्येव उक्तं खलु। मात् इति पदस्य प्रयोजनं वर्णयन्ति इत्युक्ते मात् इति न स्थापयामः चेत् का हानिः इति वदन्ति। अतः इदानीम् अदसशब्देन सह मात् इत्यस्य योगः नास्ति यदा प्रत्युदाहरणं प्रदर्शयन्ति। अतः तदानीम् एत् इत्यस्यापि सम्बन्धः भवति। अतः अदसशब्दावयवस्य एकारस्य प्रगृह्यसंज्ञा क्रियते। प्रगृह्यसंज्ञा क्रियते वा? न क्रियते। किमर्थं न क्रियते? यतोहि अदसशब्दावयव मकारात् परे ईकारः अथवा ऊकारः अस्ति चेदेव प्रगृह्यसंज्ञा क्रियते। अतः अत्र अमुके इत्यत्र अदसशब्दावयव मकारात् परे ईकारः अथवा ऊकारः नास्ति। अत्र अस्ति, अन्ते नास्ति। अस्तु, अत्र तु फलमेव नास्ति, अतः अत्र प्रगृह्यसंज्ञा न भविष्यति। पुनः यत्र करणीया, अत्र के इत्यत्र अदसशब्दावयव मकारात् परे ईकारः अथवा उकारः नास्ति। अस्तु, तर्हि अमुके इत्यस्य प्रगृह्यसंज्ञा न भविष्यति। प्रगृह्यसंज्ञा न भविष्यति चेत् अमुके इत्यस्य यदा वयं सन्धिं कुर्मः, अमुके पुनः अत्र प्रगृह्यसंज्ञा नास्ति अत्र, अतः प्रकृतिभावोऽपि न भविष्यति। अतः यः विधिः प्राप्नोति सामान्यतया सः विधिः प्रवर्तिष्यते। तर्हि कः विधिः प्राप्यते अत्र विचिन्त्य किञ्चित् वदन्तु। आम्, केन सूत्रेण? एङ्गः पदान्तादति। अस्तु, पदान्त एङ् अपि अस्ति, पुनः अत् अपि अस्ति, अतः पूर्वरूपं भविष्यति। तर्हि द्वयोः स्थाने एकारः, पुनः अमुके एवम् अवग्रहः, पुनः
त्यजामः, अद्य समयः समाप्तः प्रायः। श्वः पुनः अस्माकं निपातसंज्ञायाः प्रकरणम् आयास्यति। पुनः निपात